श्रीगुरुभ्यो नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। विगतभागे श्रीरघुवीरगद्यान्तर्गत किष्किन्धाकाण्डः समाप्तिं गतः। तत्र अन्तिमः घट्टः वालिवधः उपवर्णितः। ततः परं साक्षात् सुन्दरकाण्डे प्रवेशो भवति श्रीरघुवीरगद्ये। किन्तु अनयोः घट्टयोः मध्ये अर्थात् वालिवधघट्टात् सुन्दरकाण्डप्रवेशपर्यन्तं केचन मुख्यसन्निवेशाः सन्ति। तेषां सङ्ग्रहणं कृत्वा तेषां किञ्चिदिव स्पर्शामात्रलाभं प्राप्य सुन्दरकाण्डं प्रति गच्छामः वयं। वालिवधसमनन्तरं सुग्रीवपट्टाभिषेकः, ततः परं माल्यवानिति पर्वते रामलक्ष्मणयोः वासः, तत्रैव मासचतुष्टयं निवसन्तौ एतौ भ्रातरौ रामलक्ष्मणौ। ततः परं वानरसेनासङ्ग्रहः, सीतान्वेषणप्रक्रिया आरभ्यते। ततः परं सुन्दरकाण्डस्य आरम्भः जायते। अत्र विशिष्य सुग्रीवस्य पट्टाभिषेकविषये श्रीमद्रामायणे अयं श्लोकः उक्तः। अभ्यषिञ्चन्त सुग्रीवं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा। अर्थात् वसवः, अष्टवसवः सन्ति देवलोके। ते वासवं सहस्राक्षं वासवम् इन्द्रं यथा अभ्यषिञ्चन् तद्वत् तं सुग्रीवं प्रसन्नेन सुगन्धिना अभ्यषिञ्चन्। सोऽपि अभिषिक्तो अभवत् सुग्रीवः अधुना किष्किन्धाराज्यस्य प्रभुरभूत् इति कथनस्य तात्पर्यं। सुग्रीवः न केवलं स्वराज्यं पुनः प्राप्तवान्, अपि च तेन सह राज्येन सह स्वभार्यां रुमामपि प्राप्तवान्। इतोपि सुग्रीवः स्वप्रजावतीं तारां परिणीतवान्। यथा तेषां वानराणां प्रथा वर्तते, पतेः मरणानन्तरं देवरेण सह परिणयः तेषां प्रथा वर्तते, तद्वत् तारामपि परिणीतवान् सुग्रीवः। अनेन आहत्य राज्यं प्राप्तं स्त्रीजनाः प्राप्ताः। अत्यन्तसन्तुष्टः सुग्रीवः। वालिवधः आषाढमासे समभूत्। ततः परं मासत्रयं यद्भवति वर्षाकालः। तदानीं सीतान्वेषणे पुरोगतिर्न भवति, न क्वचित् गन्तुं शक्यते इति कृत्वा रामलक्ष्मणौ समीपस्थे माल्यवानिति पर्वते तयोः वासं कल्पयित्वा अधुना सुग्रीवः राज्यं पालयन् सुखम् अनुभवति स्म। अत्र वर्षऋतोः आगमनं, तस्य वर्णनञ्च आदिकविः अत्यन्त सुशोभनया रीत्या श्रीमद्रामायणे करोति। अत्र उदाहरणरूपेण श्लोकद्वयं प्रस्तूयते। नवमासधृतं गर्भं भास्करस्य गभस्तिभिः पीत्वा रसं समुद्राणां द्यौः प्रसूते रसायनम्। अत्र एकस्मिन् वत्सरे 12 मासाः भवन्ति। तेषु 9 मासपर्यन्तं गर्भं धृत्वा भास्करस्य गभस्तिभिः किरणैः पीत्वा रसं समुद्राणां, समुद्रेषु जलं पीत्वा द्यौः प्रसूयते रसायनं। 9 मासगर्भं धृत्वा यथा एका स्त्री पुत्रं वा पुत्रीं वा प्रसूते, तद्वत् शिशुं प्रसूते यथा स्त्री, तद्वत् द्यौः प्रसूते रसायनम् इति अत्यन्तशोभनया रीत्या वर्णयति वाल्मीकिः। वर्षऋतौ मेघानां घोषः कथं श्रूयते इत्यस्मिन् विषयेपि अन्यः कश्चन श्लोकः उक्तः। मेघकृष्णाञ्जिनधराः धारा यज्ञोपवीतिनः मारुतापूरितगुहाः प्रधीता इव पर्वताः। मेघकृष्णाञ्जिनधराः धारा यज्ञोपवीतिनः। यज्ञोपवीतिनः बालाः
ब्रह्मचारिणः यथा वेदघोषं कारयन्ति तद्वत् मारुतापूरितगुहाः वायुना पूरिताः गुहाः वनेषु प्रधीता इव पर्वताः। प्रधीताः अत्यन्त उत्कृष्टतया वेदाध्ययनं कृतवन्तः ये विद्यार्थिनो भवन्ति ब्रह्मचारिणः तेषामिव वेदध्वनिं कुर्वन्तः सन्ति इति वेदध्वनेः वेदघोषस्य उपमानं मारुतापूरितगुहेभ्यः आगच्छन्यः वायुः वर्तते तेषां ध्वनिना सह उपमाति कविः। एवं मासत्रयं व्यतीतम्। अग्रे इतोपि एकः मासः गतः, तथापि किष्किन्धातः न कापि वार्ता। सुग्रीवः किं कुर्वन्नस्ति इति न ज्ञातम्। एवम् अग्रे यत् कार्यं करणीयम्, अधुना तु वर्षाकालः अवसितः, अग्रे सीतान्वेषणे पुरोगतिं प्राप्तुं शक्यते अस्माभिः इति चिन्तनेन वस्तुतः वर्षाकालसमनन्तरमेव सुग्रीवेण आगन्तव्यं, किन्तु इतोपि न समागतः। प्रतीक्ष्य एकमासपर्यन्तं तदनु रामः अत्यन्तकोपेन लक्ष्मणं कथयति, अयं सुग्रीवः भोगेषु रतः स्वकर्तव्यं विस्मृतवान् इति भाति, अतः तत्र किष्किन्धां प्रति गत्वा सुग्रीवम् अग्रिमं कर्तव्यं स्मारयतु इति कथयन् रामः इत्थं कथयति, सामात्यपरिषत्क्रीडन् पानमेव उपसेवते शोकदीनेषु नास्मासु सुग्रीवः कुरुते दयाम् उच्यतां गच्छ सुग्रीवस्त्वया वत्समहाबल मम रोषस्य यद्रूपं ब्रूयाश्चैवमिदं वचः। मम वचनया तमुच्यतां सुग्रीवं तत्र किष्किन्धां प्रति गत्वा यत् वालिः यस्मिन् मार्गे गतः समार्गः अधुनापि न पिहितः। एवं कर्तव्येषु कार्येषु यदि विलम्बः क्रियते तर्हि वालिः येन मार्गे गतः तस्मिन् मार्गे एव त्वामपि अहं प्रेषयिष्ये इति स्मारयतु तम् इति लक्ष्मणं प्रति रामस्य कथनमिदं। न सङ्कुचितः पन्था येन वाली हतो गतः समये तिष्ठ सुग्रीव मा वालिपथमन्वगाः। वालिपथं मा अन्वगाः। वाली यस्मिन् पथे मार्गे गतवान् तत्र गन्तुं प्रयतते भवान् अधुना। समये तिष्ठ यद् अङ्गीकृतम् आवयोर्मध्ये अग्निसाक्षितया यदि अहं तव साहाय्यं करोमि, भवान् प्रत्युपकाररूपेण मम साहाय्यं करिष्यति इति यः समयः आवयोर्मध्ये जातः तस्य विस्मरणं मास्तु। यदि विस्म्रियते तर्हि तस्य दण्डः अनुभोक्तव्यः भवति इति स्मारयतु इति कथयति। अत्र समयोल्लङ्घनं क्रियते, तत्र दण्डः कः इत्यपि वर्णयति स्वयम्। एक एव रणे वाले शरेण निहतो मया त्वां तु सत्यादतिक्रान्तं हनिष्यामि सबान्धवं। सबान्धवं सर्वान् वानरान् हनिष्यामि समये न तिष्ठति चेत्। वालिनः विषये तु प्रसङ्गः भिन्नः। अयमेव एक एव दुष्टः, स एव मारितव्यः इति मया मारितः वालिः एक एव, किन्तु शत्रुशेषं विना भवन्तम् अहं मारयिष्ये समये न तिष्ठति चेत्। सत्यादतिक्रान्तं सत्यादतिक्रमति चेत् एतादृशदण्डः अवश्यं भवति इति लक्ष्मणेन सह सन्देशं प्रेषयति रामः। लक्ष्मणोऽपि किष्किन्धां गच्छति। तत्र पश्यति सुग्रीवः प्रासादे क्वचित् वर्तते स्वस्त्रीजनैः सह। विशिष्य तत्र तारापि वर्तते। तारया सह सुखम् अनुभवति सः तदानीम्। आगतः अयं लक्ष्मणः तस्य पुत्रेण अर्थात् तस्याः तारायाः यः पुत्रः वर्तते अङ्गदः, वालिनः पुत्रः, तेन सन्देशं प्रेषयति। लक्ष्मणः आगतो वर्तते, अत्यन्तक्रुद्धोऽपि वर्तते इति सूच्यतां तम् इति सुग्रीवम्। सोऽपि समागत्य अङ्गदः
सन्देशं कथयति। अनेन अत्यन्तभयभीतः सन् सुग्रीवः कुतो आगतः लक्ष्मणः इति विचारयितुं प्रयतते। तदानीं तु द्वयोः सुग्रीवतारयोः या स्थितिरस्ति तं दृष्ट्वा तु रुमायाः परिग्रहस्तु अनेन सुग्रीवेण कृतः। अनया सह तारामपि स्वभार्यारूपेण स्वीकृतवान् अयं सुग्रीवः इति अत्र अस्माभिः अवगन्तुं शक्यते। साक्षात् तस्मिन् सन्दर्भे लक्ष्मणं सम्मुखीकर्तुम् आवश्यकं धैर्यं तस्मिन् नास्ति। अतः सः तारामेव कथयति, त्वं गत्वा लक्ष्मणेन सह सम्भाषणं कुरु, अग्रे अहम् आगमिष्ये इति तां कथयति तारां। सन्दर्भेऽस्मिन् इमे श्लोकाः उक्ताः श्रीमद् रामायणे। न मे दुर्व्याहृतं किञ्चित् नापि मे दुरनुष्ठितं लक्ष्मणो राघवभ्राता क्रुद्धः किमिति चिन्तये अहं राघवभ्राता लक्ष्मणः किमर्थं क्रुद्धः। न मे दुर्व्याहृतं किञ्चित्, न मया किञ्चित् अधर्मः अनुष्ठितः, केन कारणेन अयं लक्ष्मणः अधुना क्रुद्धः कुपितः इति नावगम्यते इति सुग्रीवस्य वचनमिदं। तदनन्तरं यदा सुग्रीवः तारां कथयति लक्ष्मणं प्रति गन्तुं, तत्र तेन सह लक्ष्मणेन सह वार्तालापं कर्तुं च प्रेरयति तारां। तारा कथम् आगता इत्यस्मिन् विषये अयं श्लोकः उक्तः। सा प्रस्खलन्ती मदविह्वलाक्षी प्रलम्बकाञ्ची गुणहेमसूत्रा सलक्ष्मणा लक्ष्मणसन्निधानं जगामतारा नमिताङ्गयष्टिः। सा प्रस्खलन्ती मदविह्वलाक्षी, अर्थात् तयापि मदिरा पीता वर्तते। कथञ्चित् झटिति आगन्तव्यमित्युक्ते तत्रैव तस्यामेव स्थित्यां मधुपानेन मदविह्वलाक्षी स्वाभरणानि कुत्र कुत्र पतितानि कस्मात् स्खलन्तः सन्ति इत्यपि अज्ञात्वा आगता इयं तारा इति कथयति अयं श्लोकः। भवतु तारा समायाति, लक्ष्मणं पृच्छति, लक्ष्मणोऽपि तस्य समाधानं वदति। यदि तस्मिन्नेव सन्दर्भे यदि सुग्रीवः समागतः तर्हि साक्षात् लक्ष्मणः तं हन्यादपि। तत्तादृशकोपयुक्तः क्रुद्धः अधुना लक्ष्मणः, किन्तु एषा स्त्री समागता खलु इति तया सह सम्भाषणं करोति लक्ष्मणः। अनेन तस्य क्रोधस्य शान्तिः किञ्चिदिव जाता। ततः परं समायाति महाराजः सुग्रीवः। सीतान्वेषणार्थं तेन यद्यत् कृतम् एतावता तत्सर्वं वर्णयति। एवञ्च विविधपर्वतस्थलेषु विद्यमानाः वानरगणाः, तेषाम् आह्वानं कृतं मया, ते अधुना आगच्छन्तः सन्ति इति यदा सुग्रीवः कथयति, तस्मिन्नेव क्षणे अन्ये एते वानराः भूमेः विविधपर्वतस्थानेषु विद्यमानाः वानराः सर्वे तत्र भजरङ्गदलरूपेण समायान्ति। सर्वे हाहाकारं जयजयकारम् उद्घोषयन्तः तत्र समायान्ति। सर्वेपि माल्यवत्पर्वतं प्रति गच्छन्ति, रामेण सह मिलन्ति। रामम् आश्वसति सुग्रीवः, अधुना अवश्यं सीतान्वेषणे भवतः साहाय्यमहं करिष्ये। मम आवयोः यः समयः आसीत् तस्य पालनम् अनुपालनम् अहम् अवश्यं करिष्ये इति प्रतिज्ञाय विविधवानरान् विविधदिक्षु गन्तुं प्रेरयति। मासाभ्यन्तरे सीता कुत्र वर्तते इति अन्विष्य आगन्तव्यम् इत्यपि नियमं कल्पयति। अत्र अयं प्रश्नः भवति, रावणस्तु दक्षिणस्यां दिशि वर्तते, सीतां तस्यामेव दिशि नीतवान् इत्यपि यदा ज्ञातं, तदानीं दशसु दिक्षु वानराणां प्रेषणे औचित्यं किम् इति अस्ति औचित्यं।
रावणः अत्यन्तकुटिलबुद्धिः। यद्यपि सः सीतां दक्षिणस्यां दिशि एव नीतवान्, तथापि तदनन्तरम् अत्र विगतमासचतुष्टये प्रायशः सः अन्यत्र तां नीतवान् स्यात्। दक्षिणस्यां दिशि सा न स्यात्। वस्तुतः एते वानरगणाः विविधासु दिक्षु ये गताः, तेषाम् अन्वेषणेन इदं तु सत्यम् अवश्यम् आगमिष्यति इति, यत् अन्येषु दिक्षु सा नास्ति, एकस्मिन्नेव स्थाने सा वर्तते इति निष्कर्षः प्राप्तव्यः। अत एव सुग्रीवेण 8 दिक्षु वानराः प्रेषिताः। मासाभ्यन्तरे एकमासस्य व्यवधिरपि दत्तः। तदभ्यन्तरे पुनरागत्य सीता कुत्र वर्तते इति वार्ता श्रावितव्या इति नियमः। वानरसैन्ये सर्वापेक्षयापि अत्यन्तदक्षः, कार्यसिद्धौ निपुणः हनुमानेव इति सुग्रीवोऽपि जानाति। अत एव तं हनुमन्तं दक्षिणस्यां दिशि प्रेषयति। तत्र गत्वा सीता कुत्र वर्तते इति अन्विष्य आगन्तव्यम् इति। ततः पूर्वं रामः हनुमता सह मिलति, स्वाङ्गुलीयकं प्रदास्यति। यदि सीता तत्र प्राप्येत तर्हि अभिज्ञानाय इदमङ्गुलीयकं प्रदातव्यम् इत्यपि कथयति। रामस्य आशीर्वादं प्राप्य तस्मात् प्रस्थितो भवति हनुमान्। हनुमता सह दक्षिणस्यां दिशि केचन अन्ये वानराः अपि प्रेषिताः। तस्मात् किष्किन्धातः प्रस्थिताः ते सर्वेपि वानराः तत्तद्दिक्षु गमनम् आरभन्ते। दक्षिणस्यां दिशि गन्तव्यम् इति यः गणः वानरसेना उक्ता वर्तते, तद्गणः दक्षिणस्यां दिशि गच्छति। तत्र तैः कण्डूवनम् इति स्थानं प्राप्यते। दाहेन पिपासया सन्तप्ताः वानराः बहुदूरं गच्छन्ति। वने, तस्मिन् वने, कण्डूवने जलबिन्दुरपि न दृश्यते। तत्र एका गुहा वर्तते। तस्याः गुहातः केचन पक्षिणः बहिरागच्छन्तः सन्ति इति पश्यन्ति वानराः सर्वे। एवं तत्र तस्मात् गुहात् ये पक्षिणः आगच्छन्तः सन्ति ते सर्वे सारसपक्षिणः इति अभिज्ञास्यन्ति वानराः। अनेन इदं तु सिद्धं तत्र गुहायां जलं वर्तते इति। बुभुक्षया पिपासया च सम्पीडिताः एते वानराः सर्वे गुहां प्रविशन्ति। एषा गुहा स्वयंप्रभा इति तपस्विन्याः कस्याश्चित् गुहा एषा। तस्याः वपुः हेमवर्णे देदीप्यमानतया शोभते स्म। अद्भुताः सराः, अत्युत्तमफलानि, पुष्पाणि, तरवः, जलाशयाः, तत्र सर्वत्र समृद्धिर्दृश्यते गुहायामस्याम्। तत्र ये वानराः गताः ते सर्वेपि यथेष्टम् अटन्ति, फलानाम् अशनं कुर्वन्ति, खेलनं कुर्वन्ति। किन्तु अन्ततो गत्वा बहिर्कथं गन्तव्यम् इति मार्गः न दृश्यते। एवम् अटन् अटन् गुहायामेव ते सर्वे स्वयंप्रभा इति या तपस्विनी वर्तते तां पश्यन्ति। एवं तामेव प्रार्थयन्ति बहिर्गन्तुं मार्गं प्रदर्शयतु इति। तदा सा तपस्विनी, यदि बहिर्गन्तुं मार्गं ज्ञास्यन्ति भवन्तः पदे पदे पुनः पुनः अत्रैव आगच्छन्तो भवन्ति, अतः सर्वे अक्षिनिमीलनं कृत्वा तिष्ठन्तु इत्युक्त्वा सर्वान् वानरान् स्वदिव्यदृष्ट्या दिव्यशक्त्या गुहातः बहिः करोति एषा स्वयंप्रभा इति तपस्वी। यदा एते सर्वेपि वानराः बहिरागतवन्तः तदानीं फाल्गुणमासस्य लक्षणानि दृश्यन्ते। एतावता सीतान्वेषणार्थं यः अवधिः दत्तः वर्तते स च अवधिः परिसमाप्ता।
अग्रे पश्यन्ति वानराः सर्वे तत्र समुद्रः सर्वत्र जलमेव दृश्यते। नाग्रे गन्तुं शक्यते इति स्थितिरापतिता वर्तते। एवं तदानीम् अङ्गदः गुहायामेव पुनः प्रविशामहे, सुखेन जीवेम, पुनर्गच्छामश्चेत् सुग्रीवः अस्मान् हन्यात्, अधुना सीतान्वेषणाय न कोऽपि समयः अवशिष्टः, अतः गुहायां पुनः प्रविशामहे इति वानरान् प्रति कथयति अङ्गदः। तदानीमेव हनुमान् स्वसमयस्फूर्त्या सर्वान् वानरान् अनुनयति। वस्तुतस्तु अत्र सर्वेपि वानराः कान्दिशीकाः सन्तः प्रायोपवेशः कर्तव्यः, अर्थात् आत्मत्यागः एव वरम् इति प्रतिभाति इति निश्चयो जातः समेषां। तस्यामेव अवस्थायां तेषु कश्चन कथयति यत् अस्मदपेक्षया जटायुरेव धन्यः, रामकार्यार्थं तेन स्वप्राणत्यागः कृतः, सीतान्वेषणे असमर्थाः वयं सर्वे, तादृशमार्गमेव गन्तव्यम्, आत्मत्यागः कर्तव्यः इति निश्चिन्वन्ति सर्वेपि वानराः। तदानीं हनुमान् सर्वान् अनुनयति यत् अयं मार्गो न, अवश्यं कश्चन उपायः स्यात् इतोपि अग्रे गन्तुम्, अग्रे दक्षिणस्यां दिशि लङ्कायां सीता वर्तते न वा इति ज्ञातुम् उपायः अवश्यं वर्तेत, चिन्तिष्यामः इति। तत्रैव तैः सह अर्थात् वानरैः सह मिलति जटायोः भ्राता कश्चन सम्पातिः इति। सम्पातिः ज्येष्ठः, जटायुः कनिष्ठः भ्राता। अनयोः कथा एवम् उक्ता, एतौ द्वौ अपि भ्रातरौ समुद्रमथनकालात् जीवन्तौ इति। तयोः कथा इत्थं वर्तते, एकदा द्वौ अपि पक्षिणौ गरुडौ भ्रातारौ च, तयोः एका स्पर्धा जाता इति। कः अनयोः उन्नतस्थाने आकाशे डयितुं समर्थो भवति इति। यदा जटायुः सूर्यसमीपं गतः, भ्रातुः पङ्खौ सूर्यकिरणैः दग्धौ भवतः इति आशङ्क्य स्वपङ्खद्वयेन तमालिङ्ग्य अर्थात् जटायुमालिङ्ग्य रक्षति सम्पातिः। अनेन जटायुस्तु रक्षितः, किन्तु सम्पातेः पङ्खयोः नाशः जातः। तदारभ्य सम्पातिः आकाशे डयितुं न समर्थो भवति। निशाकरः इति कश्चन महर्षिः तस्य उपचारं कृत्वा, तव पङ्खौ त्वया पुनः प्राप्नुतः, चिन्ता मा कुरुत इति धैर्यं पूरयति सम्पातौ। वानरवीराः कालान्तरे अत्र आगमिष्यन्ति। यदा त्वं रामकार्ये साहाय्यं करोति तदा तव पङ्खद्वयं प्राप्यते त्वया। तदारभ्य अत्रैव स्थित्वा तपः आचरति स्म सम्पातिः। तदर्थम् अर्थात् सम्पातये प्रतिदिनम् आहारं प्रेषयति स्म निशाकरः। अर्थात् अयं पक्षी अधुना डयितुम् असमर्थः, अनेन आहारसम्पादनायापि असमर्थः। अनेन कारणेनैव निशाकरः तदर्थं तस्य प्राणरक्षणार्थं पोषणार्थं च आहारं प्रेषयति स्म अयं महर्षिः। भवतु एषा वर्तते पुरातनी कथा। प्रकृतमनुसरामश्चेत् अधुना वानरवीराः अत्र समायान्तः यत्र सम्पातिर्वर्तते। सम्पातिना सह बिलन्ति सर्वेपि वानराः। सम्पातिः पृच्छति,
अत्र अनया संख्यया वानराः कथं समायान्तः इति तदानीं पुनः सर्वापि राजा दशरथो नाम इत्यारभ्य सर्वे पुनः रामकथां श्रावयन्ति। एतावत्पर्यन्तं यत् घटितं तत्सर्वं कथयन्ति। तदन्तर्गततया जटायोः मरणवार्तामपि श्रावयन्ति। जटायोः स्वभ्रातुः मरणवार्तां श्रुत्वा अत्यन्तखिन्नः सम्पातिः अत्र एवमपि कथयन्ति वानराः, अधुना वयं समुद्रमेनम् अधिगन्तुमसमर्थाः, प्राणत्यागं विना उपायशून्याः वयम् इति। वस्तुतः कपीनां रात्रौ दृष्टिः न्यूना भवति, किन्तु गृध्राणां तथा न। रात्रौ अपि अत्यन्तसूक्ष्मदृष्टयः ते भवन्ति। तदा सम्पातिस्तु अधुना गृध्रः पक्षिविशेषः सः कथयति, भवन्तः सर्वे यदि माम् उन्नीयन्ति तर्हि समुद्रपारे किं वर्तते इति परिशील्य कथयितुं शक्नोम्यहम् इति। वस्तुतः सम्पातिः स्वपङ्खद्वयस्य नष्टकारणतः डयितुम् असमर्थः खलु। अतः वानराः सर्वे एकस्य उपरि अन्यः इति सोपानवत् पर्वतमेकं सम्पाद्य तत्र सम्पातिं प्रापयन्ति। तस्मात् सम्पातिः पश्यति, लङ्कां पश्यति, सर्वापि नगरी परिशीलिता तेन। तत्र प्रसादाः, अपरत्र अशोकवाटिका, तत्र सीता च वर्तते इति ज्ञायते। एवं यत्तेन दृष्टं तत्सर्वं कथयित्वा सहस्रस्तम्भमण्टपे एषा कन्या एका सीता तत्र उपविष्टा वर्तते, सा मया दृष्टा इत्यपि वानरान् प्रति कथयति। भवतां शुभं भवतु इत्युक्त्वा, यतोहि अत्र रामकार्ये साहाय्यं कृतवान् इति कारणेन सः स्वपङ्खद्वयं यन्नष्टं तत् पुनः प्राप्स्यति। प्राप्तेन पङ्खद्वयेन सः डयन् ततः गच्छति। एषा कथा अत्र भवतु वानरैः अयं विषयः ज्ञातः यत् इतोप्यग्रे समुद्रस्य अपरे पारे लङ्का इति नगरी वर्तते, तत्र सीता वर्तते इति एतावत् ज्ञातं तैः। अग्रे अधुना अन्या समस्या वर्तते, समुद्रस्य पारं कथं गन्तव्यम् इति। वानरसैन्ये अत्यन्तवृद्धः जाम्बवान् इति। सः कथयति, अहं समुद्रं लङ्घयितुं शक्नोमि, किन्तु मया पुनरागन्तुं न शक्यते इति। भवतु, तेन किमपि न प्रयोजनं सेत्स्यति खलु। एवम् अन्ये ये जनाः सन्ति, ये वानराः सन्ति सेनायां, तेषां समेषां शक्तिः कीदृशी वर्तते, अस्य समुद्रस्य लङ्घनं को वा कुर्यात् इति चर्चा अत्यन्तसुदीर्घतया प्रवर्तते। तदानीं जाम्बवान् एव कथयति, एक एव समर्थः अस्मिन् विषये, अस्य कार्यस्य साधनाय अयम् एकः हनुमान् एव इति। किन्तु हनुमान् स्वप्रभावं स्वयं न जानाति, तस्य स्मारणं कर्तव्यम् इत्युक्त्वा सर्वेपि वानराः हनुमन्तं प्रार्थयन्ति। स्वप्रभावविषये स्वयं तदानीं स्मृत्वा हनुमान् लङ्काप्रवेशार्थं प्रस्थानं करोति। एतस्मात् घट्टात् सुन्दरकाण्डम् आरप्स्यते। रघुवीरगद्ये एतावता यदुक्तम् अस्मिन् भागे तस्य सर्वस्य प्रस्तावो नास्ति, तथापि कथा सुष्ठु अवगन्तव्या इत्युक्तौ एतेषां घट्टानाम् अवगमनं भवतु इति धिया यथाशक्ति उक्तम्। वयमधुना सुन्दरकाण्डे प्रविशामहे। सुन्दरकाण्डमधिकृत्य वस्तुतस्तु श्रीरघुवीरगद्ये एका एव पङ्क्तिः
उक्ता वर्तते, यतोहि पूर्वमपि अस्माकं चर्चा जाता अस्मिन् विषये बहुधा, यत् श्रीरघुवीरगद्यस्य उद्देश्यं तु श्रीरामसङ्कीर्तनमेव। अतः सुन्दरकाण्डे सर्वत्र हनुमतः प्रसङ्गः, सीतायाः प्रसङ्गः, रावणस्य तस्य लङ्कायाः प्रसङ्ग एव, रामः तत्र नायात्येव तस्य प्रसङ्गः। अतः एकया पङ्क्त्या एव सर्वं सुन्दरकाण्डं समाहितं वर्तते श्रीरघुवीरगद्ये। सुन्दरकाण्डस्य अनेके विशेषाः सन्ति। तेषां विषये किञ्चिदिव ज्ञात्वा अग्रिमे भागे श्रीरघुवीरगद्योक्तपङ्क्तिः का वर्तते सुन्दरकाण्डमधिकृत्य, इतोपि सुन्दरकाण्डे रोचकाः घट्टाः के सन्ति इत्यस्मिन् विषये चर्चा प्रवर्तते। ततः पूर्वं सुन्दरकाण्डस्य विशेषांशाः के इति पश्यामः। श्रीमद्रामायणे आहत्य 68 सर्गाः सन्ति। अस्याः सङ्ख्यायाः काचित् विशेषता वर्तते। एवञ्च पारम्परिकतया सप्तसर्गी पारायणक्रमः इति कश्चन क्रमः वर्तते। कार्यसिद्ध्यर्थं सुन्दरकाण्डस्य पारायणं कुर्वन्ति जनाः इत्ययम् अंशस्तु सर्वैः ज्ञात एव। तथापि 68 सर्गाणाम् एवञ्च सप्तसर्गीपारायणक्रमे कश्चन विशेषोऽपि वर्तते। सप्तसर्गीपारायणक्रमः इत्युक्तौ यथा कश्चन 68 सर्गाणां पारायणं कुर्वन् प्रतिदिनं सप्तसर्गाणां पारायणं करोमि इति आरभ्यते, तर्हि 9 दिनेषु पारायणस्य प्रथमप्रयत्नः क्रियते चेत् इतोपि 5 सर्गाः अवशिष्यन्ते अन्तिमे दिने खलु। अर्थात् प्रतिदिनं 7 सर्गाणां पारायणं यदि कश्चन करोति, सम्पूर्ण 68 सर्गाणां पारायणं प्रायशः 9मे दिने 63 सर्गाणां पारायणं सम्पूर्णं भवति, इतोपि 5 सर्गाः अवशिष्यन्ते। अनेन 5 सर्ग समुच्चयेन सह पुनः आरम्भतः सर्गद्वयं योज्यते चेत् 10मे दिने 7 सर्गाणां पारायणं भवति। पुनः एवमेव आरभ्य द्वितीयपर्याये 9 दिनेषु 68 सर्गाणां पारायणं भवति, इतोपि सर्गत्रयम् अवशिष्यते। सर्गत्रयेण सह पुनः प्रथमसर्गादारभ्य, अर्थात् सुन्दरकाण्डस्थ एव प्रथमसर्गचतुष्टयं पठ्यते, तर्हि अन्तिमे दिने 7 सर्गाणां पारायणं समाप्यते। एवं रीत्या यदि अन्तिमे दिने 67 सर्गाणामपि समाप्तिपर्यन्तं पठ्यते चेत् अत्रयं विशेषो वर्तते। 7 इति संख्याम् अधिकृत्य 68 सर्गाणां पारायणम् एवं यदि कश्चन करोति, अत्र विशेषस्तु सम्पूर्णस्य सुन्दरकाण्डस्य पारायणं 7 वारं करणीयं भवति। 7 वारं पुनः पुनः पुनश्चर्येण क्रियते, तदानीम् 68 सर्गाणां सम्पूर्णं पठनं भवेत्। एवञ्च इदं सम्पूर्णम्, अर्थात् 7 पर्यायेषु सुन्दरकाण्डस्य पारायणं 68 पुनः 68 दिनेषु सम्पादयितुम् अस्माभिः शक्यते। अत्र एषः क्रमः सप्तसर्गीपारायणक्रमः इति कश्चन वर्तते। अत्र संख्यानां स्वारस्यमिदम्। आहत्य 68
सर्गाः सन्ति। प्रत्येकं दिने 7 सर्गाणां पारायणेन 7 प्रयत्नेषु पुनः 68 दिनेषु च सम्पूर्णस्य सुन्दरकाण्डस्य पारायणं 7 वारं कर्तुं शक्यते इति अयं कश्चन विशेषः। एतदारभ्य सुन्दरकाण्डे अनेके विशेषाः सन्ति। सुन्दरकाण्डमधिकृत्य रघुवीरगद्यस्था या पङ्क्तिर्वर्तते तस्याः उल्लेखः अपि च इतोपि सुन्दरकाण्डे ये मुख्यघट्टाः सन्ति तेषां चर्चा अग्रिमे भागे क्रियते। स्वस्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।